जावा मध्ये लाजिकल् आपरेटर्स् विषयकपाठं प्रति स्वागतम्। अस्मिन् पाठे वयं लाजिकल् आपरेटर्स् इत्येतत् उपयुज्य मल्टिपल् एक्स्प्रेषन्स् इत्येतत् कथं परिशीलनीयं तथा फक्किकाम् उपयुज्य आद्यतायाः अतिक्रमणं कथं कर्तव्यम् इत्यादीनि अध्येष्यामः। अस्मिन् पाठे वयम् उबुन्तु 11.10 जेडीके 1.6 एक्लिप्स 3.7 इत्येतान् उपयुञ्जामहे। एतस्य पाठस्य अभ्यासार्थं भवन्तः रिलेशनल् आपरेटर्स् विषये जानीयुः, अन्यथा तत्सम्बद्धस्य ट्युटोरियल् कृते अस्माकं जालपुटं पश्यन्तु। लाजिकल् आपरेटर्स् इत्येतं मल्टिपल् कण्डीषन्स् इत्येतेषां परिशीलनार्थम् उपयुञ्ज्महे। जावायाम् उपलभ्यमानस्य लाजिकल् आपरेटर्स् इत्यस्य आवलिः अत्र अस्ति। एण्ड, ओर्, नोट् एतेषां विषये सविस्तरं ज्ञास्यामः। एक्लिप्स् इत्येतत् आरभामहे। अत्र एक्लिप्स् IDE तथा अवशिष्टसङ्केतार्थम् अपेक्षितं स्केलिटन् अस्ति। अहं लाजिकल् आपरेटर्स् नाम्नः पाठं सिद्धं कृत्वा मैन् विधानं योजितवान् अस्मि। वयमिदानीं कानिचन वेरियेबल्स् उत्पादयामः। बूलियन् b। वयं कण्डीषन् इत्यस्य फलितं b मध्ये सङ्गृह्णीयाम। इन्ट् अगे समं 11। इन्ट् वेइट समं 42। वयम् एकस्याः व्यक्तेः वयः तथा भारं च प्राप्तवन्तः। वयम् 18 वर्षापेक्षया न्यूनवयसः तथा कनिष्ठं 40 kg विद्यमानान् जनान् परीक्षयामः। तत् कथं कर्तव्यमिति पश्यामः। b समं अगे लेस् देन् 18 एम्पर्सेण्ड् वेइट ग्रेटर देन् समं 40। अस्मिन् वाक्ये द्वयम् एक्स्प्रेषन्स् तथा तयोः मध्ये द्वयम् एम्पर्सेण्ड् चिह्नानि युक्तानि सन्ति। एतद् वयः 18 अपेक्षया न्यूनमस्ति वा तथा भारः 40 प्रति समम् अस्ति वा आहोस्वित् अधिकम् इति परीक्षां करोति। एतत् आपरेषन् एण्ड आपरेषन् इति वदन्ति। वयमिदानीं b इत्यस्य मौल्यं मुद्रापयामः। सिस्टम् डाट् आउट डाट् प्रिंटल्न b। संरक्ष्य रन् कुर्वन्तु। वयमिदानीं फलितं ट्रू जातं द्रष्टुं शक्नुमः, यतः कण्डीषन् द्वयमपि तृप्तिदायकमस्ति। वयमिदानीं वेइट इत्येतत् परिवर्तयामः, तदा एकं कण्डीषन् तृप्तिकरं न भवति। पश्चात् कोड् रीरन् कुर्मः। 42 इत्येतं 32 प्रति परिवर्तयामः। संरक्ष्य रन् कुर्वन्तु। इदानीं फलितं फाल्स् इति भवति। एवं किमर्थं चेत् वयसः कण्डीषन् लेस् देन् 18 इति तृप्तिकरमस्ति, किन्तु भारस्य कण्डीषन् ग्रेटर् देन् आहोस्वित् समं 40 इत्येतत् तृप्तिकरं नास्ति। एण्ड आपरेषन् इत्येतस्य फलितं ट्रू भवितुं कण्डीषन् द्वयमपि सम्यक् विद्यमानम् अपेक्षते। तस्मात् अस्माकं फलिते फाल्स् इत्येतत् प्राप्तवन्तः। एवं रीत्या एम्पर्सेण्ड् चिह्नद्वयम् एण्ड आपरेषन् इत्येतत् कर्तुम् उपयुञ्जामहे। इदानीं वयं वयः तथा भारं च प्राप्तवन्तः, तथा तयोः अन्यतरं तृप्तिदायकं भवति चेत् अलम् इति वदामः। अन्यथा अस्माभिः प्रथमं कण्डीषन् आहोस्वित् द्वितीयं कण्डीषन् सम्यगस्ति वा इति द्रष्टव्यं भवेत्। एतत् ओर् आपरेषन् इत्येतत् उपयुज्य क्रियते। वयमिदानीं पूर्वतनं कण्डीषन् निष्कासयामः। तथा च नुदन्तु अगे लेस् देन् ओर् इक्वल टु 15 पैप् वेइट लेस् देन् ओर् इक्वल टु 30। अत्र कण्डीषन् द्वयं तथा तयोः मध्ये पैप् चिह्नद्वयम् अस्ति। एतद्वाक्यं दत्तयोः उभयोः मध्ये न्यूनातिन्यूनम् एकं कण्डीषन् तृप्तिदायकमस्ति वा इति परीक्षां करोति। वयमिदानीं कोड् रन् कृत्वा फलितं पश्यामः। संरक्ष्य रन् कुर्वन्तु। फलितं ट्रू जातं पश्यामः। एवं किमर्थं चेत् ओर् आपरेषन्
एण्ड ऑपरेशन इव कंडीशन द्वयमपि सम्यक् भवेत् इति न अपेक्षते। एतत् कनिष्ठम् एकं कंडीशन सम्यक् विद्यमानम् अपेक्षते। वेट इत्यस्य कंडीशन तृप्तिकरं नास्ति चेदपि एज इत्यस्य कंडीशन तृप्तिकरम् अस्ति इत्यतः वयं फलितं ट्रू इत्येतत् प्राप्नुमः। इदानीं कंडीशन द्वयमपि यथा दोषः भवेत् तथा एज इत्येतदपि परिवर्तयामः, तथा फलितं पश्यामः। 11 इत्येतत् 18 प्रति परिवर्तयन्तु। संरक्ष्य रन् कुर्वन्तु। इदानीं फलितं फाल्स् जातमस्ति, यतः कंडीशन द्वयमपि तृप्तिकरं नास्ति। एवं वयं पैप् चिह्नद्वयं OR ऑपरेशन कर्तुम् उपयुञ्ज्महे। इदानीं 15 वर्षापेक्षया अधिकवयोयुक्तानां तथा 30 किलो अपेक्षया भारं विद्यमानानां जनानां परीक्षणापेक्षा अस्ति इति वदामः। अन्यथा इदमिदानीं कृतस्य साक्षात् विरुद्ध कंडीशन इत्येतस्य परीक्षणस्य अपेक्षा अस्ति। एतादृशसन्दर्भेषु वयं नोट् ऑपरेशन उपयुञ्ज्महे। आदौ कंडीशन इत्येतत् फक्किकायाः अन्तः योजयन्तु। तथा कंडीशन इत्येतस्य आदौ आश्चर्यसूचकचिह्नं योजयन्तु। आश्चर्यसूचकचिह्नस्य उपयोगेन फक्किकायाः अन्तः विद्यमानस्य विरुद्धं कंडीशन परीक्षयामः। पूर्वतनं फलितं फाल्स् आसीत् इत्यतः तदिदानीं निश्चयेन ट्रू भवत्येव। पश्यामः। संरक्ष्य रन् कुर्वन्तु। यथा वयं पश्यामः फलितं पूर्वतनस्यापेक्षया विरुद्धमेवास्ति। एवं आश्चर्यसूचकचिह्नम् उपयुज्य नोट् ऑपरेशन कृतवन्तः। वयमिदानीं 15 वर्षापेक्षया न्यूनं विद्यमानाः जनाः अपेक्षिताः इति वदामः। आहोस्वित् 18 वर्षापेक्षया कनीयाः 40 किलो अपेक्षया न्यूनभाराः जनाः। एतत् कंडीशन कथं कर्तुं शक्यते इति पश्यामः। पूर्वतनं कंडीशन निष्कास्य नुदन्तु एज् लेस् देन् 15 और एज् लेस् देन् 18 तथा वेट् लेस् देन् 40। यथा वयं पश्यामः इदं कंडीशन एव भ्रमाम् उत्पादयति। तदपेक्षया OR ऑपरेशन पूर्वं करोति वा आहोस्वित् एण्ड ऑपरेशन इति न ज्ञायते। एतद् ऑपरेटर इत्यस्य आद्यताम् अवलम्ब्य अस्ति। एतादृशसन्दर्भेषु वयं फक्किकाम् उपयुज्य आद्यताम् अतिक्रान्तुं शक्नुमः, तथा कंडीशन स्पष्टीकर्तुं शक्यते। तस्मात् फक्किकां योजयामः। कोड रन् कुर्मः। संरक्ष्य रन् कुर्वन्तु। इदानीं प्रथमं एज् लेस् देन् 15 इत्येतत् कंडीशन तृप्तिकरं नास्ति चेदपि द्वितीयं कंडीशन एज् लेस् देन् 18 तथा वेट् लेस् देन् 40 तृप्तिकरमस्ति। तस्मात् फलितं ट्रू जातमस्ति। नियमानुसारं फक्किकायाः उपयोगः सन्दिग्धतां निवार्य एक्स्प्रेशन् स्पष्टीकरोति। एवं विधया मल्टिपल कंडीशन्स् परीक्षणार्थं लॉजिकल ऑपरेटर्स् इत्येतत् उपयुञ्ज्महे। अत्र असौ पाठः समाप्यते। वयम् एतावता लॉजिकल ऑपरेटर्स् विषये, लॉजिकल ऑपरेटर्स् उपयुज्य मल्टिपल एक्स्प्रेशन्स् इत्येतेषां परीक्षणम्, आवरणमुपयुज्य आद्यतायाः अतिक्रमणं कथम् इत्यादीनि अधीतवन्तः। अस्य पाठस्य अभ्यासरूपेण दर्शितं एक्स्प्रेशन् द्वयं सममस्ति वा इति परीक्षां कुर्वन्तु। एतत् स्पोकन् ट्युटोरियल् प्रोजेक्ट् विषये अधिकं ज्ञातुं कृपया एतस्मिन् लिंक मध्ये प्राप्यमानं वीडियो पश्यन्तु। एतत् स्पोकन् ट्युटोरियल् प्रोजेक्ट् सारांशं वदति। भवतां समीपे समीचीनं बैण्डविड्थ नास्ति चेत् एतत् अवचित्य द्रष्टुं शक्यते। पाठमिमम् आधारीकृत्य स्पोकन् ट्युटोरियल् गणः कार्यशालाम् आयोजयति। ये च ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि ददाति। अधिकज्ञानाय contact@spoken-tutorial.org एतत् ईमेल द्वारा सम्पर्कं कुर्वन्तु। स्पोकन् ट्युटोरियल् प्रोजेक्ट् टाक् टु अ टीचर इति परियोजनायाः भागः अस्ति। एतं प्रकल्पं राष्ट्रिय साक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थयति। अधिकज्ञानाय spoken-tutorial.org/nmeict-intro अत्र पश्यन्तु।
अस्य पाठस्य अनुवादकः बेंगलूरुतः रुक्माङ्गद आर्यः तथा प्रवाचकः ऐ ऐ टी बाम्बेतः वासुदेवः। धन्यवादः।